ॐ अस्य श्रीचण्डिकाया ब्रह्मवसिष्ठविश्वामित्रशापविमोचनमन्त्रस्य वसिष्ठनारदसंवादसामवेदाधिपतिब्रह्मणा ऋषयः सर्वेश्वर्यकारिणी श्रीदुर्गा देवता चरित्रत्रयं बीजं ह्रीं शक्तिः त्रिगुणात्मस्वरूपचण्डिका शापविमुक्तो मम सङ्कल्पितकार्यसिद्ध्यर्थे जपे विनियोगः। ॐ ह्रीं ह्रीं रेतस्वरूपिण्यै मधुकैडभमर्दिन्यै ब्रह्मवसिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ रं रक्तस्वरूपिण्यै महिषासुरमर्दिन्यै ब्रह्मवसिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षुं क्षुधास्वरूपिण्यै देववन्दितायै ब्रह्मवसिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ छां छायास्वरूपिण्यै दूतसंवादिन्यै ब्रह्मवसिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शं शक्तिस्वरूपिण्यै धूम्रलोचनघातिन्यै ब्रह्मवसिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ तं तृषास्वरूपिण्यै चामुण्डमुण्डवधकारिण्यै ब्रह्मवसिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षां क्षान्तिरूपिण्यै रक्तबीजवधकारिण्यै ब्रह्मवसिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ जां जातिरूपिण्यै निशुम्भवधकारिण्यै ब्रह्मवसिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ लं लज्जास्वरूपिण्यै शुम्भवधकारिण्यै ब्रह्मवसिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शां शान्तिरूपिण्यै देवस्तुत्यै ब्रह्मवसिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ श्रं श्रद्धास्वरूपिण्यै सकलफलदात्रे ब्रह्मवसिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ श्रीं बुद्धिस्वरूपिण्यै महिषासुरनाशिन्यै ब्रह्मवसिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ कां कान्तिस्वरूपिण्यै राजवरप्रदायै ब्रह्मवसिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ मां मातृस्वरूपिण्यै अनर्गलमहिमासहितायै ब्रह्मवसिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ ह्रीं श्रीं दुं दुर्गायै सं सर्वेश्वर्यकारिण्यै ब्रह्मवसिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ ऐं ह्रीं क्लीं नमः शिवायै अभद्यकवचस्वरूपिण्यै ब्रह्मवसिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ क्रीं काले काले ह्रीं फट् स्वाहायै ऋग्वेदस्वरूपिण्यै ब्रह्मवसिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ ऐं ह्रीं क्लीं महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्यै त्रिगुणात्मिकायै दुर्गायै नमः। इत्येवं हि महामन्त्रान् पठित्वा परमेश्वर चण्डीपाठं दिवारात्रौ कुर्याद्देव न संशयः। एवं मन्त्रं न जानाति चण्डीपाठं करोतु यः। आत्मानं चैव दातारं क्षीणं कुर्यान्न संशयः। छिन्न कुर्यान्न संशया। ॐ नमः इति। ॐ अस्य श्री चण्डिकाया ब्रह्मवशिष्ठविश्वामित्रशापविमोचनमन्त्रस्य वशिष्ठनारदसंवाद सामवेदाधिपति ब्रह्मणा ऋषयः सर्वेश्वर्यकारिणी श्रीदुर्गा देवता चरित्रत्रयं बीजं ह्रीं शक्तिः त्रिगुणात्मस्वरूपचण्डिका शापविमुक्तो मम सङ्कल्पितकार्यसिद्ध्यर्थे जपे विनियोगः। ॐ ह्रीं ह्रीं रेतस्वरूपिण्यै मधुकैडभमर्दिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ रं रक्तस्वरूपिण्यै महिषासुरमर्दिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षुं क्षुधास्वरूपिण्यै देववन्दितायै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ छां छायास्वरूपिण्यै दूतसंवादिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शं शक्तिस्वरूपिण्यै धूम्रलोचनघातिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ तं तृषास्वरूपिण्यै चामुण्डमुण्डवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षां क्षान्तिरूपिण्यै रक्तबीजवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ जां जातिरूपिण्यै निशुम्भवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ लं लज्जास्वरूपिण्यै शुम्भवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शां शान्तिरूपिण्यै देवस्तुत्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ श्रं श्रद्धास्वरूपिण्यै सकलफलदात्रे ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ श्रीं बुद्धिस्वरूपिण्यै महिषासुरनाशिन्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ कां कान्तिस्वरूपिण्यै राजवरप्रदायै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ मां मातृस्वरूपिण्यै अनर्गलमहिमासहितायै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ ह्रीं श्रीं दुं दुर्गायै सं सर्वेश्वर्यकारिण्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ ऐं ह्रीं क्लीं नमः शिवायै अभद्यकवचस्वरूपिण्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ क्रीं काले काले ह्रीं फट् स्वाहायै ऋग्वेदस्वरूपिण्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ ऐं ह्रीं क्लीं महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्यै त्रिगुणात्मिकायै दुर्गायै नमः। इत्येवं हि महामन्त्रान्। पठित्वा परमेश्वर। चण्डीपाठं दिवारात्रौ कुर्याद्देव न संशयः। एवं मन्त्रं न जानाति चण्डीपाठं करोतु यः। आत्मानं चैव दातारं क्षीणं कुर्यान्न संशयः। छिन्न कुर्यान्न संशया। ॐ नमः इति। ॐ अस्य श्री चण्डिकाया ब्रह्मवशिष्ठविश्वामित्रशापविमोचनमन्त्रस्य वशिष्ठनारदसंवाद सामवेदाधिपति ब्रह्मणा ऋषयः सर्वेश्वर्यकारिणी श्रीदुर्गा देवता चरित्रत्रयं बीजं ह्रीं शक्तिः त्रिगुणात्मस्वरूपचण्डिका शापविमुक्तो मम सङ्कल्पितकार्यसिद्ध्यर्थे जपे विनियोगः। ॐ ह्रीं ह्रीं रेतस्वरूपिण्यै मधुकैडभमर्दिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ रं रक्तस्वरूपिण्यै महिषासुरमर्दिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षुं क्षुधास्वरूपिण्यै देववन्दितायै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ छां छायास्वरूपिण्यै दूतसंवादिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शं शक्तिस्वरूपिण्यै धूम्रलोचनघातिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ तं तृषास्वरूपिण्यै चामुण्डमुण्डवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षां क्षान्तिरूपिण्यै रक्तबीजवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ जां जातिरूपिण्यै निशुम्भवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ लं लज्जास्वरूपिण्यै शुम्भवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शां शान्तिरूपिण्यै देवस्तुत्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ श्रं श्रद्धास्वरूपिण्यै सकलफलदात्रे ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ श्रीं बुद्धिस्वरूपिण्यै महिषासुरनाशिन्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ कां कान्तिस्वरूपिण्यै राजवरप्रदायै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ मां मातृस्वरूपिण्यै अनर्गलमहिमासहितायै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ ह्रीं श्रीं दुं दुर्गायै सं सर्वेश्वर्यकारिण्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ ऐं ह्रीं क्लीं नमः शिवायै अभद्यकवचस्वरूपिण्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ क्रीं काले काले ह्रीं फट् स्वाहायै ऋग्वेदस्वरूपिण्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ ऐं ह्रीं क्लीं महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्ये त्रिगुणात्मिकायै दुर्गायै नमः। इत्येवं हि महामन्त्रान् पठित्वा परमेश्वर चण्डीपाठं दिवारात्रौ कुर्याद्देव न संशयः। एवं मन्त्रं न जानाति चण्डीपाठं करोतु यः। आत्मानं चैव दातारं क्षीणं कुर्यान्न संशयः। छिन्न कुर्यान्न संशया। ॐ नमः इति। ॐ अस्य श्री चण्डिकाया ब्रह्मवशिष्ठविश्वामित्रशापविमोचनमन्त्रस्य वशिष्ठनारदसंवाद सामवेदाधिपति ब्रह्मणा ऋषयः सर्वेश्वर्यकारिणी श्रीदुर्गा देवता चरित्रत्रयं बीजं ह्रीं शक्तिः त्रिगुणात्मस्वरूपचण्डिका शापविमुक्तो मम सङ्कल्पितकार्यसिद्ध्यर्थे जपे विनियोगः। ॐ ह्रीं ह्रीं रेतस्वरूपिण्यै मधुकैडभमर्दिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ रं रक्तस्वरूपिण्यै महिषासुरमर्दिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षुं क्षुधास्वरूपिण्यै देववन्दितायै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ छां छायास्वरूपिण्यै दूतसंवादिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शं शक्तिस्वरूपिण्यै धूम्रलोचनघातिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ तं तृषास्वरूपिण्यै चामुण्डमुण्डवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षां क्षान्तिरूपिण्यै रक्तबीजवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ जां जातिरूपिण्यै निशुम्भवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ लं लज्जास्वरूपिण्यै शुम्भवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शां शान्तिरूपिण्यै देवस्तुत्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ श्रं श्रद्धास्वरूपिण्यै सकलफलदात्रे ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ श्रीं बुद्धिस्वरूपिण्यै महिषासुरनाशिन्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ कां कान्तिस्वरूपिण्यै राजवरप्रदायै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ मां मातृस्वरूपिण्यै अनर्गलमहिमासहितायै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ ह्रीं श्रीं दुं दुर्गायै सं सर्वेश्वर्यकारिण्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ ऐं ह्रीं क्लीं नमः शिवायै अभद्यकवचस्वरूपिण्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ क्रीं काल्ये काले ह्रीं फट् स्वाहायै ऋग्वेदस्वरूपिण्ये ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ ऐं ह्रीं क्लीं महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्ये त्रिगुणात्मिकायै दुर्गायै नमः। इत्येवं हि महामन्त्रान् पठित्वा परमेश्वर चण्डीपाठं दिवारात्रौ कुर्याद्देव न संशयः। एवं मन्त्रं न जानाति चण्डीपाठं करोतु यः। आत्मानं चैव दातारं क्षीणं कुर्यान्न संशयः। छिन्न कुर्यान्न संशया। ॐ नमः इति। ॐ अस्य श्री चण्डिकाया ब्रह्मवशिष्ठविश्वामित्रशापविमोचनमन्त्रस्य वशिष्ठनारदसंवाद सामवेदाधिपति ब्रह्मणा ऋषयः सर्वेश्वर्यकारिणी श्रीदुर्गा देवता चरित्रत्रयं बीजं ह्रीं शक्तिः त्रिगुणात्मस्वरूपचण्डिका शापविमुक्तो मम सङ्कल्पितकार्यसिद्ध्यर्थे जपे विनियोगः। ॐ ह्रीं ह्रीं रेतस्वरूपिण्यै मधुकैडभमर्दिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ रं रक्तस्वरूपिण्यै महिषासुरमर्दिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षुं क्षुधास्वरूपिण्यै देववन्दितायै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ छां छायास्वरूपिण्यै दूतसंवादिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शं शक्तिस्वरूपिण्यै धूम्रलोचनघातिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ तं तृषास्वरूपिण्यै चामुण्डमुण्डवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षां क्षान्तिरूपिण्यै रक्तबीजवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ जां जातिरूपिण्यै निशुम्भवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ लं लज्जास्वरूपिण्यै शुम्भवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शां शान्तिरूपिण्यै देवस्तुत्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ श्रं श्रद्धास्वरूपिण्यै सकलफलदात्रे ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ श्रीं बुद्धिस्वरूपिण्यै महिषासुरनाशिन्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ कां कान्तिस्वरूपिण्यै राजवरप्रदायै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ मां मातृस्वरूपिण्यै अनर्गलमहिमासहितायै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ ह्रीं श्रीं दुं दुर्गायै सं सर्वेश्वर्यकारिण्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ ऐं ह्रीं क्लीं नमः शिवायै अभद्यकवचस्वरूपिण्ये ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ क्रीं काले काली ह्रीं फट् स्वाहायै ऋग्वेदस्वरूपिण्ये ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ ऐं ह्रीं क्लीं महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्ये त्रिगुणात्मिकायै दुर्गायै नमः। इत्येवं हि महामन्त्रान् पठित्वा परमेश्वर चण्डीपाठं दिवारात्रौ कुर्याद्देव न संशयः। एवं मन्त्रं न जानाति चण्डीपाठं करोतु यः। आत्मानं चैव दातारं क्षीणं कुर्यान्न संशयः। छिन्न कुर्यान्न संशया। ॐ नमः इति। ॐ अस्य श्री चण्डिकाया ब्रह्मवशिष्ठविश्वामित्रशापविमोचनमन्त्रस्य वशिष्ठनारदसंवाद सामवेदाधिपति ब्रह्मणा ऋषयः सर्वेश्वर्यकारिणी श्रीदुर्गा देवता चरित्रत्रयं बीजं ह्रीं शक्तिः त्रिगुणात्मस्वरूपचण्डिका शापविमुक्तो मम सङ्कल्पितकार्यसिद्ध्यर्थे जपे विनियोगः। ॐ ह्रीं ह्रीं रेतस्वरूपिण्यै मधुकैडभमर्दिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ रं रक्तस्वरूपिण्यै महिषासुरमर्दिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षुं क्षुधास्वरूपिण्यै देववन्दितायै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ छां छायास्वरूपिण्यै दूतसंवादिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शं शक्तिस्वरूपिण्यै धूम्रलोचनघातिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ तं तृषास्वरूपिण्यै चामुण्डमुण्डवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षां क्षान्तिरूपिण्यै रक्तबीजवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ जां जातिरूपिण्यै निशुम्भवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ लं लज्जास्वरूपिण्यै शुम्भवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शां शान्तिरूपिण्यै देवस्तुत्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ श्रं श्रद्धास्वरूपिण्यै सकलफलदात्रे ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ श्रीं बुद्धिस्वरूपिण्यै महिषासुरनाशिन्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ कां कान्तिस्वरूपिण्यै राजवरप्रदायै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ मां मातृस्वरूपिण्यै अनर्गलमहिमासहितायै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ ह्रीं श्रीं दुं दुर्गायै सं सर्वेश्वर्यकारिण्यै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ ऐं ह्रीं क्लीं नमः शिवायै अभद्यकवचस्वरूपिण्यै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ क्रीं काल्यै काली ह्रीं फट् स्वाहायै ऋग्वेदस्वरूपिण्यै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ ऐं ह्रीं क्लीं महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्यै त्रिगुणात्मिकायै दुर्गायै नमः। इत्येवं हि महामन्त्रान् पठित्वा परमेश्वर चण्डीपाठं दिवारात्रौ कुर्याद्देव न संशयः। एवं मन्त्रं न जानाति चण्डीपाठं करोतु यः। आत्मानं चैव दातारं क्षीणं कुर्यान्न संशयः। छिन्न कुर्यान्न संशया। ॐ नमः इति। ॐ अस्य श्री चण्डिकाया ब्रह्मवशिष्ठविश्वामित्रशापविमोचनमन्त्रस्य वशिष्ठनारदसंवाद सामवेदाधिपति ब्रह्मणा ऋषयः सर्वेश्वर्यकारिणी श्रीदुर्गा देवता चरित्रत्रयं बीजं ह्रीं शक्तिः त्रिगुणात्मस्वरूपचण्डिका शापविमुक्तो मम सङ्कल्पितकार्यसिद्ध्यर्थे जपे विनियोगः। ॐ ह्रीं ह्रीं रेतस्वरूपिण्यै मधुकैडभमर्दिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ रं रक्तस्वरूपिण्यै महिषासुरमर्दिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षुं क्षुधास्वरूपिण्यै देववन्दितायै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ छां छायास्वरूपिण्यै दूतसंवादिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शं शक्तिस्वरूपिण्यै धूम्रलोचनघातिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ तं तृषास्वरूपिण्यै चामुण्डमुण्डवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षां क्षान्तिरूपिण्यै रक्तबीजवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ जां जातिरूपिण्यै निशुम्भवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ लं लज्जास्वरूपिण्यै शुम्भवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शां शान्तिरूपिण्यै देवस्तुत्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ श्रं श्रद्धास्वरूपिण्यै सकलफलदात्रे ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ श्रीं बुद्धिस्वरूपिण्यै महिषासुरनाशिन्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ कां कान्तिस्वरूपिण्यै राजवरप्रदायै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ मां मातृस्वरूपिण्यै अनर्गलमहिमासहितायै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ ह्रीं श्रीं दुं दुर्गायै सं सर्वेश्वर्यकारिण्यै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ ऐं ह्रीं क्लीं नमः शिवायै अभद्यकवचस्वरूपिण्यै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ क्रीं काले काली ह्रीं फट् स्वाहायै ऋग्वेदस्वरूपिण्यै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ ऐं ह्रीं क्लीं महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्यै त्रिगुणात्मिकायै दुर्गायै नमः। इत्येवं हि महामन्त्रान् पठित्वा परमेश्वर चण्डीपाठं दिवारात्रौ कुर्याद्देव न संशयः। एवं मन्त्रं न जानाति चण्डीपाठं करोतु यः। आत्मानं चैव दातारं क्षीणं कुर्यान्न संशयः। छिन्न कुर्यान्न संशया। ॐ नमः इति। ॐ अस्य श्री चण्डिकाया ब्रह्मवशिष्ठविश्वामित्रशापविमोचनमन्त्रस्य वशिष्ठनारदसंवाद सामवेदाधिपति ब्रह्मणा ऋषयः सर्वेश्वर्यकारिणी श्रीदुर्गा देवता चरित्रत्रयं बीजं ह्रीं शक्तिः त्रिगुणात्मस्वरूपचण्डिका शापविमुक्तो मम सङ्कल्पितकार्यसिद्ध्यर्थे जपे विनियोगः। ॐ ह्रीं ह्रीं रेतस्वरूपिण्यै मधुकैडभमर्दिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ रं रक्तस्वरूपिण्यै महिषासुरमर्दिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षुं क्षुधास्वरूपिण्यै देववन्दितायै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ छां छायास्वरूपिण्यै दूतसंवादिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शं शक्तिस्वरूपिण्यै धूम्रलोचनघातिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ तं तृषास्वरूपिण्यै चामुण्डमुण्डवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षां क्षान्तिरूपिण्यै रक्तबीजवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ जां जातिरूपिण्यै निशुम्भवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ लं लज्जास्वरूपिण्यै शुम्भवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शां शान्तिरूपिण्यै देवस्तुत्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ श्रं श्रद्धास्वरूपिण्यै सकलफलदात्रे ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ श्रीं बुद्धिस्वरूपिण्यै महिषासुरनाशिन्ये ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ कां कान्तिस्वरूपिण्यै राजवरप्रदायै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ मां मातृस्वरूपिण्यै अनर्गलमहिमासहितायै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ ह्रीं श्रीं दुं दुर्गायै सं सर्वेश्वर्यकारिण्यै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ ऐं ह्रीं क्लीं नमः शिवायै अभद्यकवचस्वरूपिण्यै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ क्रीं काले काली ह्रीं फट् स्वाहायै ऋग्वेदस्वरूपिण्यै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ ऐं ह्रीं क्लीं महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्यै त्रिगुणात्मिकायै दुर्गायै नमः। इत्येवं हि महामन्त्रान् पठित्वा परमेश्वर चण्डीपाठं दिवारात्रौ कुर्याद्देव न संशयः। एवं मन्त्रं न जानाति चण्डीपाठं करोतु यः। आत्मानं चैव दातारं क्षीणं कुर्यान्न संशयः। छिन्न कुर्यान्न संशया। ॐ नमः इति। ॐ अस्य श्री चण्डिकाया ब्रह्मवशिष्ठविश्वामित्रशापविमोचनमन्त्रस्य वशिष्ठनारदसंवादसामवेदाधिपतिब्रह्मणा ऋषयः सर्वेश्वर्यकारिणी श्रीदुर्गा देवता चरित्रत्रयं बीजं ह्रीं शक्तिः त्रिगुणात्मस्वरूपचण्डिका शापविमुक्तो मम सङ्कल्पितकार्यसिद्ध्यर्थे जपे विनियोगः। ॐ ह्रीं ह्रीं रेतस्वरूपिण्यै मधुकैडभमर्दिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ रं रक्तस्वरूपिण्यै महिषासुरमर्दिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षुं क्षुधास्वरूपिण्यै देववन्दितायै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ छां छायास्वरूपिण्यै दूतसंवादिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शं शक्तिस्वरूपिण्यै धूम्रलोचनघातिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ तं तृषास्वरूपिण्यै चामुण्डमुण्डवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षां क्षान्तिरूपिण्यै रक्तबीजवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ जां जातिरूपिण्यै निशुम्भवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ लं लज्जास्वरूपिण्यै शुम्भवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शां शान्तिरूपिण्यै देवस्तुत्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ श्रं श्रद्धास्वरूपिण्यै सकलफलदात्रे ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ श्रीं बुद्धिस्वरूपिण्यै महिषासुरनाशिन्यै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ कां कान्तिस्वरूपिण्यै राजवरप्रदायै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ मां मातृस्वरूपिण्यै अनर्गलमहिमासहितायै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ ह्रीं श्रीं दुं दुर्गायै सं सर्वेश्वर्यकारिण्यै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ ऐं ह्रीं क्लीं नमः शिवायै अभद्यकवचस्वरूपिण्यै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ क्रीं काले काले ह्रीं फट् स्वाहायै ऋग्वेदस्वरूपिण्यै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ ऐं ह्रीं क्लीं महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्यै त्रिगुणात्मिकायै दुर्गायै नमः। इत्येवं हि महामन्त्रान् पठित्वा परमेश्वर चण्डीपाठं दिवारात्रौ कुर्याद्देव न संशयः। एवं मन्त्रं न जानाति चण्डीपाठं करोतु यः। आत्मानं चैव दातारं क्षीणं कुर्यान्न संशयः। छिन्न कुर्यान्न संशया। ॐ नमः इति। ॐ अस्य श्री चण्डिकाया ब्रह्मवशिष्ठविश्वामित्रशापविमोचनमन्त्रस्य वशिष्ठनारदसंवाद सामवेदाधिपति ब्रह्मणा ऋषयः सर्वेश्वर्यकारिणी श्रीदुर्गा देवता चरित्रत्रयं बीजं ह्रीं शक्तिः त्रिगुणात्मस्वरूपचण्डिका शापविमुक्तो मम सङ्कल्पितकार्यसिद्ध्यर्थे जपे विनियोगः। ॐ ह्रीं ह्रीं रेतस्वरूपिण्यै मधुकैडभमर्दिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ रं रक्तस्वरूपिण्यै महिषासुरमर्दिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षुं क्षुधास्वरूपिण्यै देववन्दितायै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ छां छायास्वरूपिण्यै दूतसंवादिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शं शक्तिस्वरूपिण्यै धूम्रलोचनघातिन्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ तं तृषास्वरूपिण्यै चामुण्डमुण्डवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ क्षां क्षान्तिरूपिण्यै रक्तबीजवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्र शापाद विमुक्ता भव। ॐ जां जातिरूपिण्यै निशुम्भवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ लं लज्जास्वरूपिण्यै शुम्भवधकारिण्यै ब्रह्मवशिष्ठविश्वामित्रशापाद विमुक्ता भव। ॐ शां शान्तिरूपिण्यै देवस्तुत्यै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ श्रं श्रद्धास्वरूपिण्यै सकलफलदात्रे ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ श्रीं बुद्धिस्वरूपिण्यै महिषासुरनाशिन्यै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ कां कान्तिस्वरूपिण्यै राजवरप्रदायै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ मां मातृस्वरूपिण्यै अनर्गलमहिमासहितायै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ ह्रीं श्रीं दुं दुर्गायै सं सर्वेश्वर्यकारिण्यै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ ऐं ह्रीं क्लीं नमः शिवायै अभद्यकवचस्वरूपिण्यै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ क्रीं काले काले ह्रीं फट् स्वाहायै ऋग्वेदस्वरूपिण्यै ब्रह्मवशिष्ठविश्वामित्र शापादविमुक्ता भव। ॐ ऐं ह्रीं क्लीं महाकाली महालक्ष्मी महासरस्वती स्वरूपिण्यै त्रिगुणात्मिकायै दुर्गायै नमः। इत्येवं हि महामन्त्रान् पठित्वा परमेश्वर चण्डीपाठं दिवारात्रौ कुर्याद्देव न संशयः। एवं मन्त्रं न जानाति चण्डीपाठं करोतु यः। आत्मानं चैव दातारं क्षीणं कुर्यान्न संशयः। छिन्न कुर्यान्न संशया। ॐ नमः इति।